गणाभ्यां नमः ओम लक्ष्मी नारायणाभ्यां नमः ओम वाणी हिरण्यगर्भाभ्यां नमः ओम पुरंदराभ्यां नमः ओम संज्ञा भास्कराभ्यां नमः ओम माता पितृभ्यां नमः अग्नये नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः रक्षालया చిన్న నమస్కారం చేసుకోండి పిల్లలు ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः ब्रह्मणे नमः अच्युताय नमः सर्वज्ञाय नमः विनाशेनाय नमः विघ्नराय नमः विघ्नहरे नमः वामदेवाय नमः ब्रह्मणे नमो नमः ओम अक्षतలు తీసుకొని వాసు చూసి వెరికి वाम उत्तिष्ठन्त मूलविचाचाहयेते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्मस्समारभे नास्तिकमण्डलं प्राणायामं श्वासं पील्చుకొని వర్ధించి ఉద్ధరణి ఆచరణ ఓం భూ ओम भुवः ఓం స్వః ఓం మహః ఓం జనః ఓం నమః ఓం సత్యం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్ మామో జ్యోతిషో మృతం బ్రహ్మభూర్భువస్వరో तस्य वायुप्रदेशे कृष्णागोदावरी जम्बो द्वीपे भरतवर्षे भारतखण्डे मेरोह दक्षिणदिग्भागे श्रीशैलस्य वायुप्रदेशे कृष्णागोदावरी विष्टाय श्रीमान् शिवतः गोत्रोद्भवस्य गोत्रोद्भवाय गोत्रोद्भवस्य यजमानस्य नामधेयस्य महेन्द्र नामधेयस्य धर्मपत्नी मोनिका धर्मपत्नीस्य पुत्रस्य वेदार्थ नामधेयस्य गौतम नामधेयस्य सोमया नामधेयस्य सोमलक्ष्मी नाम्ने श्रीनिवास नामधेयस्य सृजना नाम्ने जीविका नाम्नी वसिष्ठा नामधेयस्य सहकुटुम्बानां चपटि मम गृह सौख्य सिद्ध्यर्थं मम गृहाण गृह निर्माण अर्थं कृतः समस्त दोष निवृत्ति अर्थं प्रकृतिमाता संपूर्ण अनुग्रह सिद्ध्यर्थं भूमाता अनुग्रह सिद्धि द्वारा कौशल्य दोष निवृत्ति द्वारा गृह निवासित योग्यता अधिकार सिद्ध्यर्थं मम श्री इष्टदेवता ग्रामदेवता इलवेल्पु देवता संपूर्ण अनुग्रह सिद्ध्यर्थं मम नूतन प्रवेश समयकाल गणपति देवता आराधना अहं करिष्ये सरस्वती आयान् देवी देवता पूजा धर्मजमान चतुर्दक्षकारकः कलशोदकेन पूजा द्रव्यान् सम्प्रोक्ष्य देवं सम्प्रोक्ष्य असनीते पुनस्मा चिक्षुप्रप्लार्घनो देहि भगं पुरुष्यं सौर्यं चरन्ताः श्री महागणाधिपतये नमो नमः स्वस्ति नो भव सुखो भव स्थिरासनं कुरु ध्यानं गणपतये नमः वां गोदाकरात्तमोदकं सदा विमुक्तिसाधकं वदंसकं विलासिलोकरक्षकं एकनायकं विनाशिते फलैत्यकं नमामि तं विनायकं
विघ्नेश्वर स्वामी आवाहयामि पूजयामि ध्यायामि नीलचलंडी आवाहयामि समर्पयामि हस्तयोः समर्पयामि पादयोः समर्पयामि धम्के आचमनीयोः समर्पयामि यज्ञमुखीयोः समर्पयामि देवी कल्याणधायिनीं सौभाग्यवर्धनीं चन्द्रः हरिवल्लभे शोभन्दिव्यं सर्वदा मन्दिरप्रदं मया नीतं महादेवः हरिद्राजकुङ्कुमादिचूर्णं विलेपयामि श्रीगन्धां ॐ जगन्मयाय नमः ॐ ज्योतिर्मयाय नमः ॐ गणाध्यक्षाय नमः ॐ बालचन्द्राय नमः ॐ जगद्गुरवे नमः ॐ प्रपञ्चकारणाध्यक्षाय नमः ॐ सुरविपुराय योधनाय नमः ॐ श्वेतवर्णाय नमः ॐ विघ्ननाशाय नमः ॐ जगत्त्राय नमः ॐ विष्णुवाय नमः सर्वकार्याय नमः చిట్టి చిమ్మి చేయరా ఈ తాటది సత్యాదీపం